गणानां गणपतिगं हवामहे कविं ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नो महागणाधिपतये नमः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते श्रीयवतो श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् देवीं वाचमदनयं तदेवास्तां विश्वरो वा पशवो वदन्ति सानो मन्द्रे गमो जन्दुहानाधेनुर्वागस्मानपदुष्टुदयितो अयं मुहूर्तस्व मुहूर्तो अस्तु शुभमस्तु आचम्य प्राणानायम्य आचम्य ओं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अधोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः ओं श्रीकृष्ण परब्रह्मणे नमो नमः उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभेत् दैवी गायत्री छन्दः प्राणायामे विनियोगः ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यो ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापो ज्योतिरसो अमृतं ब्रह्मवोर्भुवस्सुवरो అందరూ కూడా మమానుకుల నమస్కారం చేయండమ్మా మమ యజమానస్య ఉపాత్తదుర్దక్షయ ద్వారా శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే भरतवर्षे भरतखंडे मेरोः दक्षिण दिग्भागे श्रीशैलस्य वायव्य प्रदेशे कृष्णा गोदावर्योः मध्य प्रदेशे अस्मिन् कोटिदीप महायज्ञ दिव्यचरण सन्निधौ कोटिलिंगेश्वर दिव्यचरण सन्निधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन प्रभवादि षष्ठे संवत्सराणां मध्ये जयनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिक मासे कृष्णपक्षे द्वितीयायां वासरः वासरस्तौ तृतीयायां वासरः वासरस्तौ भानुवासरे शुभवासरे शुभ नक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टाय శోభాతిథౌ అందరూ కూడా ఒక్కసారి మీ గోత్రాన్ని మనస్సులో చెప్పండి.